ब्रह्ममुरारिसुरार्चितलिङ्गं निर्मलभासितशोभितलिङ्गं ब्रह्ममुरारिसुरार्चितलिङ्गं निर्मलभासितशोभितलिङ्गं जन्मजदुःखविनाशकलिङ्गं तत्प्रणमामि सदाशिवलिङ्गं जन्मजदुःखविनाशकलिङ्गं तत्प्रणमामि सदाशिवलिङ्गं देवमुनिप्रवरार्चितलिङ्गं कामदहनकरुणाकरलिङ्गं देवमुनिप्रवरार्चितलिङ्गं कामदहनकरुणाकरलिङ्गं रावणदर्पविनाशनलिङ्गं तत्प्रणमामि सदाशिवलिङ्गं रावणदर्पविनाशनलिङ्गं तत्प्रणमामि सदाशिवलिङ्गं सर्वसुगन्धसुलेपितलिङ्गं बुद्धिविवर्धनकारणलिङ्गं सर्वसुगन्धसुलेपितलिङ्गं बुद्धिविवर्धनकारणलिङ्गं सिद्धसुरासुरवन्दितलिङ्गं तत्प्रणमामि सदाशिवलिङ्गं सिद्धसुरासुरवन्दितलिङ्गं तत्प्रणमामि सदाशिवलिङ्गं कनकमहामणिभूषितलिङ्गं फणिपतिवेष्टितशोभितलिङ्गं कनकमहामणिभूषितलिङ्गं फणिपतिवेष्टितशोभितलिङ्गं दक्षसुयज्ञविनाशनलिङ्गं तत्प्रणमामि सदाशिवलिङ्गं दक्षसुयज्ञविनाशनलिङ्गं तत्प्रणमामि सदाशिवलिङ्गं कुङ्कुमचन्दनलेपितलिङ्गं पङ्कजहारसुशोभितलिङ्गं कुङ्कुमचन्दनलेपितलिङ्गं पङ्कजहारसुशोभितलिङ्गं संचितपापविनाशनलिङ्गं तत्प्रणमामि सदाशिवलिङ्गं संचितपापविनाशनलिङ्गं तत्प्रणमामि सदाशिवलिङ्गं देवगणार्चितसेवितलिङ्गं भावैर्भक्तिभिरेव च लिङ्गं देवगणार्चितसेवितलिङ्गं भावैर्भक्तिभिरेव च लिङ्गं दिनकरकोटिप्रभाकरलिङ्गं तत्प्रणमामि सदाशिवलिङ्गं दिनकरकोटिप्रभाकरलिङ्गं तत्प्रणमामि सदाशिवलिङ्गम् अष्टदलोपरिवेष्टितलिङ्गं सर्वसमुद्भवकारणलिङ्गं अष्टदलोपरिवेष्टितलिङ्गं सर्वसमुद्भवकारणलिङ्गम् अष्टदरिद्रविनाशनलिङ्गं तत्प्रणमामि सदाशिवलिङ्गम् अष्टदरिद्रविनाशनलिङ्गं तत्प्रणमामि सदाशिवलिङ्गं सुरगुरुसुरवरपूजितलिङ्गं सुरवनपुष्पसदार्चितलिङ्गं सुरगुरुसुरवरपूजितलिङ्गं सुरवनपुष्पसदार्चितलिङ्गं परामपदं परमात्मकलिङ्गं तत्प्रणमामि सदाशिवलिङ्गं परमपदं परमात्मकलिङ्गं तत्प्रणमामि सदाशिवलिङ्गं परमपदं परमात्मकलिङ्गं तत्प्रणमामि सदाशिवलिङ्गं परमपदं परमात्मकलिङ्गं तत्प्रणमामि सदाशिवलिङ्गं लिङ्गाष्टकम् इदं यः पुण्यं या पठे शिवसन्निधौ लिङ्गाष्टकम् इदं पुण्यं यः पठे शिवसन्निधौ शिवलोकमवाप्नोति शिवेन सह मोदते शिवलोकमवाप्नोति शिवेन सह मोदते शिवेन सह मोदते शिवेन सह मोदते हरि ओम नमः शिवाय हरि ओम नमः शिवाय शिवाय हरि ओम नमः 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 शिवाय हरि అందరూ కూడా చక్కగా అక్కడి నుంచి
మీ ఫోన్లోంచి కెమెరా తీసి ఇలాగా 5 బార్లు తిప్పండి. అన్నయ్య మంత్రం చెప్తూ ఉంటాడు చక్కగా. ఈ అన్నయ్యకి తిప్పక్కర్లా, బాబాజీకి తిప్పండి. మీ ఫోన్ ఏం ఖరాబ్ కాదు, అన్నపూర్ణమ్మ తీ పర్వాలేదు. దాచిపెట్టేసుకోరు కొంతమంది, బ్యాటరీ డౌన్ అయితే ఛార్జింగ్ పోతుంది మళ్ళా. శివాయ